श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीपादवल्लभनरसिंह सरस्वती श्रीगुरुदत्तात्रेयाय नमः। रथमध्यामश्वपूर्वां गजनादप्रपोथिनीं साम्राज्यदायिनीं देवीं गजलक्ष्मीं नमाम्यहम्। धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसन्धात्रीं धनलक्ष्मीं नमाम्यहम्। पृथ्वीगर्भसमुद्भिन्ना नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपां च धान्यलक्ष्मीं नमाम्यहम्। न मात्सर्यं न च क्रोधो न भीतिर्न च भेदधीः यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम्। पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सम्भवन्तीं च सन्ताना लक्ष्मीं देवीं नमाम्यहम्। नानाविज्ञानसन्धात्रीं बुद्धिशुद्धिप्रदायिनीं अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम्। नित्यसौभाग्यसौशील्यं वरलक्ष्मी ददाति या प्रसन्नां स्त्रीण सुलभाम् आदिलक्ष्मीं नमाम्यहम्। सर्वशक्तिस्वरूपां च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीविजय लक्ष्मीं देवीं नमाम्यहम्। अष्टलक्ष्मी समाहार स्वरूपां तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम्। दारिद्र्यदुःखहरणं समृद्धिरपि सम्पदां सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत्। सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत्। श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीपादवल्लभनरसिंह सरस्वती श्रीगुरुदत्तात्रेयाय नमः।